ॐ गङ्गणपतये नमः। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि सत्यं वच्मि, अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवनूचानामवशिष्याम् अवपश्चातादु अव उत्तरातादु अवदक्षिणातादु अवचोर्ध्वातादु अवधरातादु। सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्तं चिन्मयः, त्वम् आनन्दमयस्तं ब्रह्ममयः, त्वं सच्चिदानन्दादितीयोषि, तं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोषि। सर्वं जगदिदं तत्तो जायति, सर्वं जगदिदं त्वस्तस्तिष्ठति, सर्वं जगदिदं त्वय्लयमेषति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, तं चत्वारि वार्पदानि, त्वं गुणत्रयातीतः, त्वम् अवस्थात्रयातीतः, तं देहत्रयातीतः, तं कालत्रयातीतः, तं मूलाधारस्थितोऽसि नित्यं, तं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतरः अर्धेन्द्रतुलसितं तारेण रुद्रम्। एतत्त्वमनुस्वरूपम् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तिरूपम् बिन्दुत्तररूपम् नादस्तन्धानम् संविता सन्धिः शैषा गणेशविद्या गणकऋषिः निःश्रुद्गायत्री छन्दः गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्सवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पैः सपूजितं भक्तानुकम्पिनं देवं जगत्कारुणमर्चितम् आविर्भूतं च दृष्टादिः प्रकृते पुरुषात्तरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ॐ शान्ति शान्ति शान्तिः। ॐ गङ्गणपतये नमः। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि।
त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवनूचानामवशिष्याम् अवपश्चातात् अव उत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्तं चिन्मयः त्वम् आनन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि तं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायति सर्वं जगदिदं त्वस्तस्तिष्ठति सर्वं जगदिदं त्वयिलयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः तं चत्वारि वार्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतरः अर्धेन्द्रतुलसितं तारेण रुद्रम् एतत्त्वमनुस्वरूपम् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तिरूपम् बिन्दुत्तररूपम् नादस्तन्धानम् संवितासन्धिः शैषा गणेशविद्या गणकऋषिः निःश्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्सवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पैः सपूजितं भक्तानुकम्पिनं देवं जगत्कारुणमर्चितम् आविर्भूतं च दृष्टात् प्रकृतेः पुरुषात्तरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः ॐ शान्ति शान्ति शान्तिः ॐ गङ्गणपतये नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवनूचानामवशिष्याम्, अवपश्चातात्, अवदक्षिणातात्, अववधातात्, अवनूचानामवशिष्याम्, अवपश्चातात्, अवदक्षिणातात्, अवधरातात्, सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्तं चिन्मयः त्वम् आनन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि तं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायति सर्वं जगदिदं त्वयि प्रत्येति सर्वं जगदिदं त्वयि लयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः तं चत्वारि वार्पदानि त्वं गुणत्रयातीतः त्वं
अव उत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्तं चिन्मयः त्वम् आनन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोषि तं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोषि सर्वं जगदिदं तत्तो जायति सर्वं जगदिदं त्वस्तस्तिष्ठति सर्वं जगदिदं त्वैलयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः तं चत्वारि वार्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतरः अर्धेन्द्रतुलसितं तारेण रुद्रम् एतत्त्वमनुस्वरूपम् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तिरूपम् बिन्दुत्तररूपम् नादस्तन्धानं संवितासन्धिः शैषा गणेशविद्या गणकऋषिः निःश्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् हृदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्सवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पैः सपूजितं भक्तानुकम्पिनं देवं जगत्कारुणमर्चितम् आविर्भूतं च दृष्टादि प्रकृतेः पुरुषात्तरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः ॐ शान्ति शान्ति शान्तिः ॐ गङ्गणपतये नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवनूचानामवशिष्याम् अवपश्चात्तात् अव उत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्तं चिन्मयः त्वम् आनन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोषि तं प्रत्यक्षं ब्रह्मासि
तं ज्ञानमयविज्ञानमयोषि सर्वं जगदिदं तत्तो जायति सर्वं जगदिदं तस्तस्तिष्ठति सर्वं जगदिदं त्वैलयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः तं चत्वारि वार्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतरः अर्धेन्द्रतुलसितं तारेण रुद्रम् एतत्त्वमनुस्वरूपम् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तिरूपम् बिन्दुत्तररूपम् नादस्तन्धानम् संवितासन्धिः शैषा गणेशविद्या गणकऋषिः निःश्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्सवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पैः सपूजितं भक्तानुकम्पिनं देवं जगत्कारुणमर्चितम् आविर्भूतं च दृष्टादिः प्रकृते पुरुषात्तरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः ॐ शान्ति शान्ति शान्तिः ॐ गणपतये नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवनूचानामवशिष्याम् अवपश्चातात् अव उत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्तं चिन्मयः त्वम् आनन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोषि तं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयविज्ञानमयोषि सर्वं जगदिदं तत्तो जायति सर्वं जगदिदं तस्तस्तिष्ठति सर्वं जगदिदं त्वैलयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः तं चत्वारि वार्पदानि त्वं गुणत्रयातीतः
त्वम् अवस्थात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतरः अर्धेन्द्रतुलसितं तारेण रुद्रम् एतत्त्वमनुस्वरूपम् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तिरूपम् बिन्दुत्तररूपम् नादस्तन्धानम् संवितासन्धिः शैषा गणेशविद्या गणकऋषिः निःश्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् हृदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्सवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पैः सपूजितं भक्तानुकम्पिनं देवं जगत्कारुणमर्चितम् आविर्भूतं च दृष्टात् प्रकृतेः पुरुषात्तरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः ॐ शान्ति शान्ति शान्तिः ॐ गङ्गणपतये नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवनूचानामवशिष्याम् अवपश्चातादु अव उत्तरातादु अवदक्षिणातादु अवचोर्ध्वातादु अवधरातादु सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्तं चिन्मयः त्वम् आनन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि तं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायति सर्वं जगदिदं त्वस्तस्तिष्ठति सर्वं जगदिदं त्वैलयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः तं चत्वारि वार्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा
स्तं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतरः अर्धेन्द्रतुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपम् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तिरूपम् बिन्दुत्तररूपम् नादस्तन्धानं संवितासन्धिः शैषा गणेशविद्या गणकऋषिः निःश्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्सवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पैः सपूजितं भक्तानुकम्पिनं देवं जगत्कारुणमर्चितम् आविर्भूतं च दृष्टादि प्रकृते पुरुषात्तरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः ॐ शान्ति शान्ति शान्तिः ॐ गङ्गणपतये नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवनूचानामवशिष्याम् अवपश्चातादु अव उत्तरातादु अवदक्षिणातादु अवचोर्ध्वातादु अवधरातादु सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्तं चिन्मयः त्वम् आनन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोषि तं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोषि सर्वं जगदिदं तत्तो जायति सर्वं जगदिदं त्वस्तस्तिष्ठति सर्वं जगदिदं त्वय्लयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः तं चत्वारि वार्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतरः अर्धेन्द्रतुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपम् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तिरूपम् बिन्दुत्तररूपम्
नादस्तन्धानं संविता सन्धिः शैषा गणेशविद्या गणकऋषिः निःसृद्गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्सवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पैः सपूजितं भक्तानुकम्पिनं देवं जगत्कारुणमर्चितम् आविर्भूतं च दृष्टादिः प्रकृते पुरुषात्तरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ॐ शान्ति शान्ति शान्तिः। ॐ गणपतये नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवनूचानामवशिष्याम् अवपश्चातात् अव उत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्तं चिन्मयः त्वम् आनन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोषि तं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोषि सर्वं जगदिदं तत्तो जायति सर्वं जगदिदं त्वस्तस्तिष्ठति सर्वं जगदिदं त्वैलयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः तं चत्वारि वार्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतरः अर्धेन्द्रतुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तिरूपम् बिन्दुत्तररूपम् नादस्तन्धानं संविता सन्धिः शैषा गणेशविद्या गणकऋषिः निःसृद्गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्।
एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्सवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पैः सपूजितं भक्तानुकम्पिनं देवं जगत्कारुणमर्चितम् आविर्भूतं च दृष्टात् प्रकृतेः पुरुषात्तरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ॐ शान्ति शान्ति शान्तिः। ॐ गङ्गणपतये नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवनूचानामवशिष्याम् अवपश्चातादु अव उत्तरातादु अवदक्षिणातादु अवचोर्ध्वातादु अवधरातादु सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्तं चिन्मयः त्वम् आनन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोषि तं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोषि सर्वं जगदिदं तत्तो जायति सर्वं जगदिदं त्वस्तस्तिष्ठति सर्वं जगदिदं त्वैलयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः तं चत्वारि वार्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतरः अर्धेन्द्रतुलसितं तारेण रुद्रम् एतत्त्वमनुस्वरूपम् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तिरूपम् बिन्दुत्तररूपम् नादस्तन्धानं संवितासन्धिः शैषा गणेशविद्या गणकऋषिः निःश्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्सवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पैः सपूजितं भक्तानुकम्पिनं देवं जगत्कारुणमर्चितम् आविर्भूतं च दृष्टात् प्रकृतेः पुरुषात्तरम्
एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ॐ शान्ति शान्ति शान्तिः। ॐ गङ्गणपतये नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवनूचानामवशिष्याम् अवपश्चातादु अव उत्तरातादु अवदक्षिणातादु अवचोर्ध्वातादु अवधरातादु सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्तं चिन्मयः त्वम् आनन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोषि तं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोषि सर्वं जगदिदं तत्तो जायति सर्वं जगदिदं त्वस्तस्तिष्ठति सर्वं जगदिदं त्वय्लयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतरः अर्धेन्द्रतुलसितं तारेण रुद्रम् एतत्त्वमनुस्वरूपम् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तिरूपम् बिन्दुत्तररूपम् नादस्तन्धानम् संवितासन्धिः शैषा गणेशविद्या गणकऋषिः निःश्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्सवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पैः सपूजितं भक्तानुकम्पिनं देवं जगत्कारुणमर्चितम् आविर्भूतं च दृष्टादिप्रकृते पुरुषात्तरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ॐ शान्ति शान्ति शान्तिः। ॐ गङ्गणपतये नमः। ॐ नमस्ते गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ॐ शान्ति शान्ति शान्तिः। ॐ
ॐ गङ्गणपतये नमः। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि सत्यं वच्मि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवनूचानामवशिष्याम् अवपश्चातात् अव उत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात्। सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्तं चिन्मयः, त्वम् आनन्दमयस्तं ब्रह्ममयः, त्वं सच्चिदानन्दादितीयोषि, तं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोषि। सर्वं जगदिदं तत्तो जायति, सर्वं जगदिदं त्वस्तस्तिष्ठति, सर्वं जगदिदं त्वैलयमेषति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, तं चत्वारि वार्पदानि, त्वं गुणत्रयातीतः, त्वम् अवस्थात्रयातीतः, तं देहत्रयातीतः, तं कालत्रयातीतः, तं मूलाधारस्थितोऽसि नित्यं, तं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतरः अर्धेन्द्रतुलसितं तारेण रुद्रम्। एतत्त्वमनुस्वरूपम् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तिरूपम् बिन्दुत्तररूपम् नादस्तन्धानम् संवितासन्धिः शैषा गणेशविद्या गणकऋषिः निःश्रुद्गायत्री छन्दः गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्सवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पैः सपूजितं भक्तानुकम्पिनं देवं जगत्कारुणमर्चितम् आविर्भूतं च दृष्टात् प्रकृते पुरुषात्तरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ॐ शान्ति शान्ति शान्तिः।